अथ श्रीमद्भागवतं महापुराणं नवम स्कंधः। अथ प्रथमोऽध्यायः। वैवस्वत मनु के पुत्र राजा शुद्युम्न की कथा। राजोवाच मन्वन्तराणि शर्वाणि त्वयोक्तानि श्रुतानि मे वीर्याण्यन्यन्त वीर्यस्य हरेस्तत्र कृतानि च योऽसौ सत्यव्रतो नामो राजर्षिर्द्रविडेश्वरः ज्ञानं योतीतकल्पान्ते लेभे पुरुषसेवया स वै विवस्वतः पुत्रो मनुराशीदिति श्रुतं त्वत्तस्तस्य श्रुताश्चोक्ता इक्ष्वाको प्रमुखा नृपाः तेषां वंशं पृथक् ब्रह्मन् वंश्यानुचरितानि च कीर्तयस्व महाभाग नित्यं शुश्रूयतां हि नः ये भूता ये भविष्याश्च भवन्त्यद्य ये तेषां न पुण्यकीर्तीनां सर्वेषां वद विक्रमान्। श्रुतुवाच एवं परीक्षिता राजा सदसि ब्रह्मवादिनां हृष्टः प्रोवाच भगवन् शुकः परमधर्मवित्। श्रीशुकुवाच श्रूयतां मन श्रूयतां मानवो वंशः प्राचुरिष्येन परं तपः न शक्यते विस्तरतो वक्तुं वर्षशतैरपि। यदि हम मनुवंश का वर्णन संक्षेप में सुने तो ठीक है, और यदि विस्तार से इसे सुना जाए तो सैकड़ों वर्ष में भी इनका वर्णन संभव नहीं है। परावरेशं भूतानामात्मा यः पुरुषः परः स एवासीदिदं विश्वं कल्पान्तेऽन्यन्न किंचन तस्य नाभे समभवत् पद्मकोशो हिरण्मयः तस्मिन् यज्ञे महाराज स्वयं भूश्चतुराननः मरीचिर्मनसस्तस्य यज्ञे तस्यापि कश्यपः दाक्षयन्यां ततोदित्यां विवस्वान् भवतः श्रुतः ततो मनुः श्राद्धदेवः संज्ञायामास भारत श्रद्धायां जनयामास 10 पुत्रान् स आत्मवान् इक्ष्वाको नो नृगशर्यातिदितिर्दृष्ट करुषकान् नरिष्यन्तं प्रसद्रं च न भगं च कविं विभुम् अप्रजस्य मनो पूर्वं वसिष्ठो भगवान् किल मित्रावरुणयोरिष्टं प्रजार्थमकरोत् प्रभु तत्र श्रद्धा मनोपत्नी होतारं शमयाचत दुहितृर्थमुपागम्य प्रणिपत्य प्रयोव्रता प्रेषितोध्वर्योणा होता ध्यायं तत् सुसमाहितः हविषे व्यचरत ते नो वसटकारं मृणद्विजा हेतुस्तदव्यभिचारेण कन्येला नाम शाभवत् तां विलोक्य मनुप्राह नातिहृष्टमना गुरुम् भगवन् किमिदं जातं कर्म वो ब्रह्मवादिनां विपर्ययमहो कष्टं मैव स्यात् ब्रह्म विक्रिया यूयं मन्त्रविदो युक्तास्तपसा दग्धकिल्बिषा कुतः सङ्कल्पवैषम्यं नृतं विबुधेष्विव तन्निशम्यवचस्तस्य भगवान् प्रपितामहः होतुर्व्यतिक्रमं ज्ञात्वा वभाषेरभिनन्दनम् एतत् सङ्कल्पवैषम्यं होतुस्ते व्यभिराचत तथापि साधयिष्येते सुप्रजास्त्वं स्वतेजसा
एवं व्यवस्थितो राजन भगवान सा महायशाः औषधेदादि पुरुष मिलाया पुंस्त्व काम्यया तस्मै कामवरं तुष्टो भगवान् हरिरीश्वरः ददाविलाभवत्तेन शुद्ध्युम्न पुरुषर्वशः स एकदा महाराज विचरान मृगयां वने वृतः कतिपयामात्ये रश्वमारुह्य सैन्धवम् प्रगृह्य रुचिरं चापं क्षरांश्च परमाद्भुतान् दंशितो न मृगं वीरो जगाम दिशमुत्तराम् स्वकुमारो वनं मेरो रथस्तात् प्रविवेशः यत्रास्ते भगवान् सर्वो रममानः सहो मया तस्मिन् प्रविष्ट एवासो शोद्युम्न परवीरः अपश्यत् स्त्रियम् आत्मा मननस्वं च वळवां नृप तदा तदनुगा सर्वे आत्मलिंग विपर्ययम् दृष्ट्वा विमनसो भूवन् वीक्ष्यमाना परस्परम् राजोवाच कथमेवं गुणो देशः केन वा भगवन् कृतः प्रशमेनं समक्षक्ष्व परं कौतूहलं हिनः श्रीशुकुवाच एकदा गिरिशं दृष्टो मृषयस्तत्र सुव्रता दिशो वितिमिराभाषाः कुर्वन्तः समुपागमन् तां विलोक्याम्बिका देवी विवाशा व्रीडिता वृषं भर्तुरङ्कात् समुत्थाय नीवीमास्वत्य पर्यधात् ऋषयोऽपि तयोर्वीक्ष्य प्रसङ्गं रममाणयो निवृत्ताः प्रययुस्तस्मान्नारायणाश्रमम् तदिदं भगवानाह प्रियायाः प्रियकाम्यया स्थानं यः प्रविशेदेतत् स वै योषीद् भवेदिति तत ऊर्ध्वं वनं यद्वै पुरुषा वर्जयन्ति सा चानुचर संयुक्ता विजचार वनात् वनम् अथ तामाश्रमाभ्यासे चरन्ति प्रमदोत्तमं स्त्रीभिः परिवृतां वीक्ष्य चकमे भगवान् बुधः शापि तं चकमे शुभ्रो सोमराजसुतं पतिं स तस्यां जनयामास पुरूरवशमात्मजम् एवं स्थित्वा मनो प्राप्तः सोद्युम्नो मानवो नृपः शौष्मार स्वकुलाचार्य वसिष्ठमिति सोऽश्रुम शतां दशां दृष्ट्वा कृपया वृषपीडितः शुद्ध्योम्नस्याशयन पुंस्त्वमुपाधावत शङ्करम् तुष्टस्तस्मै स भगवान् ऋषिये प्रियमावहन् स्वां च वाचमृतं कुर्वन्निदमाह विशम्पते माशं पुमान् स भविता माशं स्त्री तव गोत्रजः इत्थं व्यवस्थया कामं शुद्ध्यं नोवतु मेदिनीम् आचार्यानुग्रहात् कामं लब्ध्वा पुंसत्वं व्यवस्यथा पालयामास जगतिं नाभ्यनन्दन् स्मतं प्रजा तस्योत्कलो गयो राजन् विमलश्च श्रुताश्रयः दक्षिणापथ राजानो बभूवुर्धर्मवत्सला ततः परिणते काले प्रतिष्ठानपति प्रभु पुरूरवश उत्सृज्य गां पुत्राय गतो वनम्। ओम नमो नारायणाय।